जहार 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 भार्यां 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 रामस्य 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 गृध्रं क्रुध्रं क्रुध्रं हत्वा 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 जटायुषं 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 कृध्रञ्च कृद्रञ्च कृद्रञ्च निहतं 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 दृष्ट्वा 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 कृतां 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 श्रुत्वा च श्रुत्वा श्रु- च श्रुत्वा च श्रुत्वा च मैथिलीं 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 जहार भार्यां रामस्य जहार भार्यां रामस्य जहार भार्यां रामस्य गृध्रं हत्वा जटायुषम् गृध्रं हत्वा जटायुषं गृध्रं हत्वा जटायुषं गृध्रं च निहतं दृष्ट्वा गृध्रं च निहतं दृष्ट्वा गृध्रं च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिलीं हृतां श्रुत्वा च मैथिलीं हृतां श्रुत्वा च मैथिलीं जहार भार्यां रामस्य गृध्रं हत्वा जटायुषम् जहार भार्यां रामस्य गृध्रं हत्वा जटायुषं जहार भार्यां रामस्य गृध्रं हत्वा जटायुषं गृध्रं च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिलीम् गृध्रं च निहतं दृष्ट्वा श्रुतां श्रुत्वा च मैथिलीं गृध्रं च निहतं दृष्ट्वा श्रुतां श्रुत्वा च मैथिलीम् जहार भार्यां रामस्य गृध्रं हत्वा जटायुषं गृध्रं च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिलीम् जहार भार्यां रामस्य गृध्रं हत्वा जटायुषं गृध्रं च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिलीं जहार भार्यां रामस्य गृध्रं हत्वा जटायुषं गृध्रं च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिलीम्